श्री दत्तप्रार्थनास्तोत्रम् त्वमसि मम दैवत्वं त्वमसि मम जीवितं त्वमसि मम सकलहितजातमेतत् त्वमसि मम चालकस्त्वमसि मम पालकः त्वमसि मम तारको दत्तदेव आर्द्रमतिकोमलं सान्द्रकरुणालयम् సాంద్రచితి సుకృతశీలం హృదయమిహ విశ్రుతయ సహసాదృతం దేవా శ్రీ దత్త దత్తభావసుధ నుండి ఇది కూర్చబడినది శ్రీ శరణాగతి दत्तात्रेय परसुखमय वेद गेय हमेय योगिध्येय हृत निज भय स्वीकृताय दुष्टागम्यं दुष्टा अगम्यं वितत विजय देवत दिव्य नित्यं विहित विनयं चाव्ययं दत्तात्रेय नमोऽस्तु ते भगवते पापक्षयम् कुर्वते दारिद्र्यं हरते भयं शमयते कारुण्यमातन्वते भक्तानुद्धरते शिवम् च ददते सत्कीर्तिमातन्वते भूतान्द्रावयते वरं प्रददते श्रेयः पते सद्गते पापीय सामहं मुख्य त्वन्तु कारुणिकाग्रनेहि दयनीयो नहि क्वापि मदरण्य इति भातिमे त्वमेव सृष्टियां दत्तात्रेय दयानिधे वयम दीनतरा पुत्राः तवा स्वरक्षणे जयतु जयतु जयत देविपूज्यो जयतु जयतु भद्रो भद्रदो भावुक जयतु जयतु नित्यो निर्मल ज्ञानवेद्यो जयतु जयतु सत्य सत्य संधो सत्यसतसंधोन यद्यहं तव पु त्रः पिता माता त्वमेव वे त्वमेव मे दयास्तन्यामृतेनाशु मातस्त्वमभिषिञ्च माम् ये त्वां चरणमापन्न कृता अभवन् अभवन्हि ते एतद्विचार्य मनसा दत्त शरणं गतः त्वन्निष्ठा परा भक्तास्तवते सुखभागिनः इति शास्त्रानुरोधेन दत्त शरणं गतः त्वभक्तस्त्वदधीनोऽहमस्मि तुभ्यं समर्पितं तनुं मनोधनं चापि कृपां कुरु ममोपरि ब्रह्मचर्यादिनाचीर्णं नाधीतविधितः श्रुतिः गार्हस्त्यं विधिना दत्त न कृतं तत्प्रसादमे न साधुसङ्गमो मे अस्ति न कृतं वृद्धसेवनं न शास्त्रशासनं दत्तकेवलं त्वं दयाङ्कुरु ज्ञाते ज्ञाति पे ज्ञाति पे धर्मे नहीं में प्रवृत्ति ही ज्ञाति अप्पे धर्मे न ततो निवृत्ति ही श्री दत्तनादे न उरुदिष्ट श्री दत्तनादे न उरुदिष्टिते न त्वया नितोष्मिता धाकरो मी कुटिक सेवा गनिर्यत स्मृश्चिन्तास्तुतिर्वचा भवन्तु दत्तमे नित्यं नित्यम् त्वदीय त्वदीया एव सर्वथा